श्री राधाष्टकम। कृष्ण भगवान की जय, राधा रानी की जय। ओम दिशि दिशि रचयन्ती सञ्चयन् नेत्रलक्ष्मी विलसितकुरलीभिः खञ्जरीटस्य खेला हृदयमधुपमल्लीं वल्लभाधीशसूनोः अखिलगुणगभीरां राधिकामर्चयामि। पितुरिह वृषभानो रत्नवायप्रशस्तिं जगति किल सयस्ते सुष्ठुवेस्तारयन्ती व्रजनृपतिकुमारं खेलयन्तीं सखीभिः सुरभिनिजकुण्डे राधिकामर्चयामि। शरदुपचितराका कौमुदीनाथकीर्ति प्रकरदमनदीक्षात् अक्षिणस्मेरवक्त्रां नटयतभिदपाङ्गोत् तुङ्गितानङ्गरङ्गां वलितरुचिररङ्गां राधिकामर्चयामि। विविधकुसुमवृन्दोत्फुल्लधं मिल्लद्धाटी विघटितमदगृह्णात् केकेपेच्छुप्रशस्तिं मधुरिपुमुखबिम्बोद्गीर्णताम्बूलराग स्फुरदमलकपोलां राधिकामर्चयामि। नलिनवदमलान्त स्नेहसिक्तां तरङ्गाम् अखिलविधिविशाखा सख्यविख्यातशीला स्फुरदगभिद नर्ग प्रेममाणिक्यपेटीं धृतमधुरविनोदां राधिकामर्चयामि। अतुलमहसि वृन्दारण्यराज्येऽभिषिक्तां निखिलसमयभर्तोः कार्तिकस्यादिदेवीम् अपरिमितमुकुन्द प्रेयसी वृन्दमुख्यां जगदघहरकीर्तिं राधिकामर्चयामि। हरिपदनखकोटि पृष्ठपर्यन्तसीमा तटमपि कलयन्तीं प्राणकोटेरभीष्टं प्रमुदितमदिराक्षी वृन्दवै दग्ध्यदीक्षा गुरुमपि गुरुकीर्तिं राधिकामर्चयामि। अमलकनकपट्टी दृष्टकाश्मीरगौरी मधुरिमलहरीभिः सम्परीतां किशोरीं हरिभुजपरिरब्ध्वां लघ्वरो माञ्चपालीं स्फुरदरुणदुकूलां राधिकामर्चयामि। तलमदमधुरिम्णां काममाधाररूपं परिपठति वरिष्ठं सुष्ठुराधाष्टकं यः अहिमकिरणपुत्री कूलकल्याणचन्द्रः स्फुटमखिलमभीष्टं तस्य तुष्टस्तनोति। इति श्री रूपगोस्वामी विरचित स्तवमालायां श्री राधाष्टकं सम्पूर्णं। कृष्ण भगवान की जय, राधा रानी की जय।